लक्षणप्रसङ्गः आसीत्। द्वितीया वृत्तिः लक्षणावृत्तिर्भवति। किमर्थं लक्षणावृत्तिः स्वीकरणीया? स वस्तुतः एतस्य स्पष्टीकरणं पञ्चमपरिच्छेदे अस्ति। एतस्य सम्यक् समाधानं मीमांसकैः दीयते, समीचीनं समाधानं दीयते। तात्पर्यवृत्तिः इति काचित् वृत्तिः। तात्पर्यवृत्तिः ज्ञायते वा भवद्भिः? तात्पर्यवृत्तिः इति वृत्तिरङ्गीक्रियते मीमांसकैः। तात्पर्यवृत्तेः किं कार्यं? तात्पर्यवृत्तिः पदानां ये अर्थाः भवन्ति तेषाम् अर्थानाम् अन्वयं करोति। भाषायां वाक्येनैव व्यवहारः करोति, शब्देन न व्यवहारः। शब्दानां समूहः वाक्यं भवति, वाक्येन व्यवहारः भवति। अतः वाक्यार्थेन व्यवहारः इति पर्यवसानं भवति। वाक्यार्थेन व्यवहारः भवति। वाक्यार्थं निष्पादयति तात्पर्यवृत्तिः। वाक्यार्थं निष्पादयति। यथा रामः सीतालक्ष्मणाभ्यां साकं वनं गतः इति वाक्यमस्ति। बहवः शब्दाः प्रयुक्ताः। तत्र रामशब्दस्था अभिधा, प्रतिशब्दं भिन्ना भिन्ना अस्ति। अभिधा भिन्ना अभिधा प्रतिशब्दं। रामशब्दस्था अभिधा दाशरथिरूपमर्थं प्रतिपाद्य विरता। ह्यः उक्तं खलु शब्दबुद्धिकर्मणां विरम्य व्यापाराभावः। सीतालक्ष्मणाभ्यां तत्र सीता नाम जानकी, जानकी सौमित्रिभ्यां अर्थं प्रतिपाद्य तत्रत्य अभिधा विरता। साकं सह, गतः यातः इति सर्वे शब्दाः ये सन्ति तत्र प्रयुक्ताः तेषु भिन्ना भिन्ना अभिधावृत्तिरस्ति। अभिधा संकेतानुसारेण कञ्चन अर्थं प्रतिपाद्य विरता। एवं भिन्नाः अर्थाः निष्पन्नाः। तदा किं भवति? रामः सीतालक्ष्मणाभ्यां वनं गतः इत्यत्र दाशरथिः जानकी सौमित्रिभ्यां साकम् इत्यस्ति भवतु सः काननं यातः। एवं अर्थाः लब्धाः। अभिधा विरता। अखण्डवाक्यार्थः कथम् इति प्रश्नः। इदानीं रामकर्तृकं वनकर्मकं गमनम् इत्युच्यते खलु। रामकर्तृकवनकर्मकगमनम् इति उच्यते। रामो वनं गच्छति इत्यत्र। अखण्डवाक्यार्थः कथम् इति प्रश्नः। उदाहरणं दातुं शक्यते। किञ्चित् गृहं निर्मेयं। गृहम् अखण्डपदार्थः, बहूनां पदार्थानां समाहारः भवति। तत्र पूर्वं वालुकाः आनीताः, सिमेण्ट् इत्यादिकम् आनीतं, शिलाः आनीताः, इष्टिकाः, पुनः तत्र स्टील् राड् इत्यादिकम् आनीतम्। एवं सर्वम् आनीय स्थापितम्। भिन्नाः अन्ये जनाः तत्तत् कार्यं कृतवन्तः। एवमेव अत्र
सर्वे शब्दाः भिन्नं भिन्नम् अर्थम् उपस्थाप्य विरताः। गृहं न निर्मितम्, गृहं नैव निर्मितम्। अथवा अस्माभिः पानकं निर्मेयम्, अथवा रोटिका निर्मेया, अथवा पायसं निर्मेयम्, एवं किमपि अस्ति। पायसार्थं किमपि धान्यमावश्यकं। शम्भुः धान्यमानीतवान्, मङ्गलः शर्करामानीतवान्, अपरः रमेशः अन्यत् क्षीरं वा किमपि आनीतवान्, जलम् आनीतवान्, अपरः पार्थोदा कोऽपि पात्रमानीय एस्केप्। पायसं न निष्पन्नम्। पायसनिर्माणस्य सामग्र्यः सन्ति। पायसकर्ता सम्प्रति जगदीशः वा अथवा भवतां तत्र कश्चन अस्ति, किं नाम अस्ति तस्य? अस्माभिः भीमः इत्युच्यते। भीमः अपि महाभारते पाचकत्वेन प्रसिद्धः। सत्यं महाभारते प्रसिद्धः भीमः, पाचकत्वेन प्रसिद्धः भीमपाकः इत्यपि उच्यते। लोकोक्तिः अस्ति। अस्य पाकः भीमपाकः भवति, नलपाकः इत्यपि उच्यते। नलमहाराजः अपि पाके प्रसिद्धः। तस्य नाम अस्माभिः न ज्ञायते स्म, भीमः इत्युक्तम् अस्माभिः। पाचकस्तु आवश्यकः। पुनः पाचन व्यापारः वस्तुसंग्रह क्रियातः भिन्ना एव क्रिया खलु। भिन्ना एव क्रिया, वस्तुसंग्रह क्रियातः भिन्ना क्रिया। एवमेव वाच्यार्थानाम् उपस्थापनरूपाया क्रिया अस्ति, तत्क्रियातः भिन्ना क्रिया वाक्यार्थनिर्माणक्रिया। पदपदार्थानां सम्बन्धं, पदार्थानां परस्परसम्बन्धं निर्माति तात्पर्यवृत्तिः। यदा सम्बन्धः परिकल्पितो भवति तदा अखण्डवाक्यं भवति। पुष्पाणि पूर्वं पृथक् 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 वर्तन्ते, यदा सूत्रेण एकत्र संयोज्यन्ते व्यवस्थया तदा मालिका भवति, तदा न पुष्पम्। तात्पर्यवृत्तिः तत्र स्थितान् वाच्यार्थान् परिशील्य तत्र परस्परं सम्बन्धं जनयति, कदाचित् सम्बन्धं न जनयति। शब्दार्थे यदि योग्यता नास्ति, आकांक्षा नास्ति अथवा आसक्तिः नास्ति चेत् तात्पर्यवृत्तिः तत्र सम्बन्धं कल्पयितुं न पारयति। तदा वाक्यार्थः न निष्पद्यते। वाक्यार्थः यदि न सम्भवति तर्हि वाक्यप्रयोगस्य कार्यमपि न सिद्ध्यति। वाक्यप्रयोगः वृथा इति भवति। तात्पर्यवृत्तिः नूतनम् अर्थं न सृजति। अभिधया ये अर्थाः उपस्थापिताः तेषां सम्बन्धमात्रं कल्पयति। तस्मात् तात्पर्यवृत्तिः अर्थप्रतिपादिका वृत्तिः न भवति, सम्बन्धकर्त्री वृत्तिः भवति। इदानीं गंगायां घोषः इति वाक्ये किं भवति? घोषः प्रवाहे स्थातुं न शक्नोति, तत्र योग्यता नास्ति। पश्यतु, योग्यता आवश्यकी। योग्यता चेदेव वाक्यं भवति। योग्यता, आकांक्षा, आसक्ति इति अंशत्रये सति पदसमूहः वाक्यम् इति नाम प्राप्नोति। तत्र योग्यता नास्ति। इदानीं
योग्यता नास्ति इति कथं ज्ञायते? तात्पर्यवृत्तिः सम्बन्धं कल्पयितुं प्रवृत्ता तत्रैव भग्ना जाता, अत एव वाक्यार्थः न निष्पद्यते। तदा वयं वदामः अत्र कापि क्षतिः अस्ति। का क्षतिः? ओ योग्यता नास्ति, तर्हि मुख्यस्य अर्थस्य बाधः। यत्र अभिधावृत्त्या उपस्थापितान् अर्थान् स्वीकृत्य तात्पर्यवृत्तिः वाच्यार्थानां मध्ये सम्बन्धं कल्पयितुं न पारयति, तदा वक्तुः इच्छा न पूर्यते। तदा अपरया वृत्त्या अर्थप्रतिपादनस्य आवश्यकता भवति। गंगायां घोषः इत्यत्र अभिधा यमर्थम् उपस्थापितवती तम अर्थं स्वीकृत्य तात्पर्यवृत्तिः अर्थसंयोजनं कर्तुं प्रवृत्ता, किन्तु सम्यक् न भवति। योग्यतायाः अभावात् तात्पर्यवृत्तिः पुनः आगत्य कृता, मया न शक्यते, यूज्लेस् अर्थाः सन्ति इति वदति। तदा शब्दतः अपरावृत्तिः आगच्छति। तर्हि गङ्गातीरे घोषः इति अर्थं स्वीकरोतु, तदा तात्पर्यवृत्तिः पश्यामि, गङ्गातीरे घोषः अस्ति, अर्थः लब्धा, संयोगः भवति, अर्थानां संयोगः भवति, सम्बन्धः कल्पयितुं शक्यः, वाक्यार्थः निष्पद्यते। तर्हि द्वितीयस्तरे तात्पर्यवृत्तिः वाक्यार्थं निष्पादयति लक्षणायाः साहाय्येन। अभिधया उपस्थापिताः अर्थाः यूज्लेस् जाताः। तदेव अभिधा एव सर्वत्र वक्तुः तात्पर्यं सम्पादयितुं न पारयति, लक्षणा आवश्यकी अस्ति। अभिधया उपस्थापिताः अर्थाः एव वाक्यार्थं न निर्मान्ति, लक्षणायाः वा व्यञ्जनायाः वा आवश्यकता अस्ति। तस्मात् अभिधा एव सर्वं करोतु इति हठः न शक्यः। मीमांसकाः बोध्यसम्बन्धो लक्षणा इति कथयन्ति। कुमारिलभट्टः प्रवर्तयः बोध्यसम्बन्धो लक्षणा। वैयाकरणाः प्राचीनाः उक्तवन्तः ये लक्षणा नास्ति, लक्षणा इति वृथा एव अङ्गीकारः इति भर्तृहरिः प्रवर्तयति। गोशब्दः गोपिण्डे यथा प्रसिद्धः तथा वाहिकादिषु अप्रसिद्धः इति कथयति। प्रसिद्धिः अप्रसिद्धिः, अभिधा एका एव वृत्तिः, सा कदाचित् प्रसिद्धा कदाचित् अप्रसिद्धा। अप्रसिद्धिस्थले भवद्भिः वृथा एव लक्षणा इति उच्यते, लक्षणायाः आवश्यकता न भवति। प्रसिद्धि अप्रसिद्धिभ्याम् एका एव वृत्तिः एवमेव दृश्यते। वाहिकः नाम कश्चन अधार्मिकः मूर्खः जनः, वाहिकः इत्युच्यते। वाहिकः गौः इति प्रयोगः कृतः। गोशब्दः प्रसिद्ध्या सास्नादिमत् पिण्डे अस्ति, अप्रसिद्धव्यवहारे तु मूर्खेत्यस्ति। अप्रसिद्धमार्गमाश्रित्य अभिधा एव तत्र मूर्खरूपमर्थं प्रतिपादयति। अग्निर्माणमका सिंहोमाणमका इत्यादि तथैव अभिधा अप्रसिद्धमार्गेण तमर्थं प्रतिपादयति, अभिधा एव वृत्तिः इति कथयति। भर्तृहरिः प्रवर्तयति। नवीनाः केचन लक्षणाम् अङ्गीकृतवन्तः। नागेशभट्टः उक्तवान्, शक्यतावच्छेदक आरोपः लक्षणः। शक्यतावच्छेदक आरोपः तत् इदानीं किञ्चित् विवरणं दुष्करमस्ति। शक्यतावच्छेदक न्यायशैल्या वदति। कस्मिंश्चित् काले न्यायशैल्या ग्रन्थं करोति चेत् श्रेष्ठः इति आसीत्। नवीनन्यायग्रन्थाः कयाचित् शैल्या
रचिता तया शैल्या ग्रन्थं करोति चेत् श्रेष्ठः इति अवधारणा आसीत्। इदानीं लोके अस्ति फिल्म् इण्डस्ट्री मध्ये ये सन्ति तेषां वेषः अनुकरणं भाषणम् इत्यादिकं ग्रेट्। शम्भुं पृच्छतु, सल्मान् खान् वत् अहं देहं सम्पादयामि इति वदति, तदनुसरणम् एवमेव तत् न्यायशैल्या ग्रन्थः क्रियते चेत् श्रेष्ठः पण्डितः। तत् किञ्चित् कौशलयुक्तं कार्यम् इति चिन्तयन्ति स्म। यतोहि नैयायिकाः किमपि जादू कृतवन्तः, अवच्छेदक अवच्छिन्न इत्यादि प्रयोगे। पृथिवी त्वावच्छिन्ना इति वदति, उत्पीठिका इति न वदति। उत्पीठिकत्वावच्छेदावच्छिन्ना किमपि वदति। स एव अर्थः, तस्य अर्थं परिशीलयामः, स एव अर्थः उत्पीठिका। घट इति वक्तव्यं, घटत्वावच्छेदकावच्छिन्नं, घटत्वम् अवच्छेदकं भवति, तदवच्छिन्नं अवच्छिन्ना भवति घटे। रामः लक्ष्मणस्य भ्राता इति वक्तव्यम्। रामः लक्ष्मणस्य ज्येष्ठभ्राता किमपि वा भवति। लक्ष्मणनिष्ठ कनिष्ठभ्रातृता निरूपित ज्येष्ठभ्रातृताधिकरणं रामः। ज्येष्ठभ्रातृत्वा अवच्छेदकावच्छिन्नः रामः। अरे लक्ष्मणनिष्ठ कनिष्ठभ्रातृता निरूपित ज्येष्ठभ्रातृत्वं रामस्य अस्ति। एवमुक्तवान्। बहु सम्यगस्ति, बहु सम्यगस्ति इति चिन्तितवन्तः। एतया शैल्या दीर्घवाक्यं कुर्वाणाः नैयायिकाः अत्यन्तं सामान्यमेव अर्थं प्रतिपादयन्तः अपि अपूर्वं किमपि प्रतिपादयन्ति इति कीर्तिं प्राप्तवन्तः। अन्यशास्त्रज्ञाः अपि बहु सम्यक् किमपि स्यात् इति चिन्तयति। जादू क्रियते। काश्यां बहवः पंडिताः कथयन्ति अद्यापि। नैयायिकाः किं कुर्वन्ति, कांश्चन व्याकरणशास्त्रवाक्यार्थान् न्यायशैल्या अभ्यस्यन्ति। कांश्चन प्रधान समर्थः पदविधिः प्रधानघट्टाः न्यायशैल्या प्रतिपादनम् अभ्यस्यन्ति। नैयायिक कुत्रचित् व्याकरणगोष्ठी भवति, तत्र गच्छति। तत्र गत्वा न्यायशैल्या पदत्वावच्छिन्न उत्करणात् इति चेत् न, एवं बहु कथयति। वैयाकरणाः न्यायशैलीं न जानन्ति। महान् पण्डितः, महान् पण्डितः। पुनः न्यायगोष्ठीम् आगच्छन्ति। ते तादृश एक्स्ट्रा अभ्यासं ये कृतवन्तः आगत्य किन्तु व्याकरणप्रस्तावम् अत्र कुर्वन्ति। नैयायिकाः व्याकरणं न जानन्ति, तेषां पुरस्तादपि महती कीर्तिः। व्याकरणशास्त्रमपि बहु सम्यक् विवृयते। उभयत्र एवं पाकं कुर्वन्ति। उभयत्र पापः अस्ति।
अलङ्कारिकाः न्यायं दूषन्ति। अन्ये केचन न्यायमिच्छन्ति। तत्रापि प्राचीनन्यायः वस्तुतः बहु रमणीयः अस्ति। प्राचीनन्यायः समीचीनं शास्त्रमस्ति। यदा कम्युनिस्ट् आगतं तदा कम्युनिस्ट् नवीनन्यायः कः कृतवान्? कृतवन्तः केचन गदाधरप्रभृतयः। नवीनन्यायः इति उच्यते। ततः आरभ्य किमपि मद्यपानं कृतम् इव किमपि भवति, तदेव जादु। व्याकरणगोष्ठीं गत्वा न्यायशैल्या प्रतिपादनं कृत्वा तत्र मोहम् उत्पादितवन्तः। तदा वैयाकरणाः, मीमांसकाः, आलङ्कारिकाः अपि द्वित्राः, वेदान्तिनः, अद्वैतिनः, विशिष्टाद्वैतिनः, द्वैतिनः सर्वे मुग्धाः, झटिति। बहु सम्यक् अस्ति। पुनः न्यायशास्त्राध्ययनं कृतं, क्रमशः कृतवन्तः। ततः परं न्यायशैल्या ग्रन्थान् रचितवन्तः। न्यायवाक्यार्थः न्यायशास्त्रस्य प्रमेयः भवद्भिः स्वीकृतो वा इति चेत् न। न्यायशास्त्रस्य प्रमेयाः न स्वीकृता, शैली स्वीकृता। एवं तत्र जातम्। शङ्कराचार्यः भाष्ये तार्किकान् मध्ये मध्ये दूषयति। मादृशानां महान् सन्तोषः भवति। तार्किकाणां दूषणं मध्ये मध्ये भवति। पुरुषोत्प्रेक्षा मात्र निबन्धनास्तर्काः अप्रतिष्ठिताः भवन्ति पुरुषोत्प्रेक्षायाः निरङ्कुशत्वात्। न्यायशास्त्रस्य यः उद्देशः अस्ति सः नष्टो जातः। वास्तविकं यत् लक्ष्यं तत् नष्टं जातं नवीनन्यायप्रवृत्त्या। पुनः न्यायशास्त्रस्य बहु उचितं अत्यन्तं युक्तं खण्डनं कृतवान् खण्डखण्डनखाद्यकारः। न्यायशास्त्रस्य श्मशानमेव कृतम्। इदानीं न्यायशास्त्रस्य प्रेतः प्रवर्तते। श्रीहर्षः एव श्मशानं पर्यन्तं गमितवान्, उत्तरक्रियामपि कृतवान्। न्यायशास्त्रं प्रथमं नाशितवन्तः बौद्धाः। बौद्धानां न्यायखण्डनवत् कोऽपि खण्डनं न कृतवान्। बौद्धानां न्यायखण्डनयुक्तिं स्वीकृत्य श्रीहर्षः खण्डनखण्डकाद्ये खण्डयति। पठन्तु कदाचित् खण्डनखण्डखाद्यग्रन्थः इत्यस्ति। अहं प्रथमं यदा अत्र आगतः तदा अत्र सन्यासिनां कृते खण्डनखण्डकाद्यः पाठनीयः इति सः ग्रन्थः मह्यं प्रदत्तः। खण्डनखण्डखाद्यः नामकरणे एव किमपि गाम्भीर्यमस्ति। अद्वैतग्रन्थः वस्तुतः, किन्तु न्यायखण्डनपरः। बौद्धाः नाशितवन्तः, मरणं जातं, किन्तु उत्तरक्रिया न जाता। श्रीहर्षः बहु सम्यक्। इदानीं किम् अस्ति? इदानीं प्रेतः चलति इति अहं कल्पयामि। तस्मात् विकृतयः अनुभूयन्ते। तर्हि उत्तरक्रिया सम्यक् न जाता, तथा नास्ति। प्रेतत्वं पापकर्मणः भवति। जीवात्मनः प्रेतत्वं पापकर्मणः भवति। सम्प्रदाये अद्यापि अस्ति
यः केवलं न्यायशास्त्रं पठति सः अग्रिमजन्मनि शुनकयोनिं प्राप्नोति। यदि न्यायशास्त्रं पठति तर्हि वेदान्तशास्त्रम् अवश्यं पठनीयमस्ति दोषप्रक्षालनाय। सम्प्रदाये अस्ति मया न उक्तम् इति तत्र ब्रूयात्। महाभारते उक्तवान् अध्यात्मशास्त्रं कस्मै न वक्तव्यम् इति न तर्कशास्त्रदग्धाय न वक्तव्यम्। तर्कशास्त्रेण यः दग्धः अभवत् तस्य मनः पूर्णतया तर्कशास्त्रेण आक्रान्तं कृतं प्रति न वक्तव्यम्। भगवद्गीताग्रन्थे अस्ति खलु अन्ते इदन्ते नातपस्काय नाभक्ताय कदाचन न चाशुश्रूषवे वाच्यम् न वाच्यमेतत् इति उक्तवान् खलु। अशुश्रूषवे न वाच्यं, यः श्रोतुं न इच्छति तस्मै न वाच्यम्। अथवा यः सेवापरः न भवति तस्मै अपि न वाच्यम्। अभक्ताय न वक्तव्यम्। अतपस्काय यः तत्र श्रमादिकं कर्तुं न इच्छति तस्मै अपि न वक्तव्यम् इति उक्तवान्। एवमेव एवं कुतः आगतमेतत्? नागेशभट्टः शक्यतावच्छेदक आरोपः लक्षणा इति वदति। शक्यतावच्छेदक आरोपः नागेशः किञ्चित् अङ्गीकृतवान्। नैयायिकाः लक्षणां प्रतिपादयन्ति, मीमांसकाः अपि प्रतिपादयन्ति। बोध्यसम्बन्धो लक्षणं तेषां लक्षणमस्ति, तेषां विवरणं कर्तुं शक्यं। महान् कालः आवश्यको भवति, अस्माकं बहु अस्ति तद्। मुख्यस्य अर्थस्य बाधे सति मुख्यार्थबाधः कथं भवति इति अस्माभिः इदानीं दृष्टं। यत्र तात्पर्यवृत्तिः अर्थानां सम्बन्धं कल्पयितुं न पारयति तत्र भवति। अर्थानां सम्बन्धं कल्पयितुं न पारयति कुतः? तत्र अर्थानां मध्ये योग्यता वा आसक्तिर्वा आकाङ्क्षा वा न भवति। तस्मात् अभिधावृत्त्या उपस्थापिताः अर्थाः वक्तुः तात्पर्यं न पूरयन्ति। तदा अपराशक्तिः आवश्यकी भवति। वाक्यार्थस्तु तात्पर्यवृत्त्या तात्पर्यवृत्ति। मुख्यस्य अर्थस्य बाधे निमित्तं किं? रूढिः अथवा प्रयोजनं। रूढिर्नाम बहोः कालात् तथा प्रयोगाभ्यासः रूढिः। प्रयोगाभ्यासः रूढिः इत्युच्यते। तथा भयङ्करादिशब्दाः प्रयुज्यते। अद्भुतं इत्यस्मिन् भयङ्करम् इति प्रयुज्यते। रूढिः। अद्भुतार्थे भयङ्करशब्दः मूलतः न युज्यते। अथवा प्रयोजनमावश्यकं, यत्किञ्चित् फलमावश्यकं। तादृशं फलमस्ति वा तर्हि मुख्यस्य अर्थस्य बाधः भवति। यत्किञ्चित् एकतरं भवेत्। रूढिप्रयोजनयोर्मध्ये यत्किञ्चित् एकतरं। पुनः लक्ष्यार्थ वाच्यार्थ लक्ष्यार्थयोर्मध्ये कश्चन सम्बन्धः आवश्यकः। सम्बन्धः अत्र कारिकायां तद्युक्तः इति प्रयोगेण दर्शितः। एवं सति यया वृत्त्या अन्यः अर्थात् वाच्यार्थात् भिन्नः अर्थः प्रतीयते, बोध्यते, ज्ञायते, सा वृत्तिः लक्षणा भवति। सा लक्षणा कीदृशी वृत्तिः? सहजा वृत्तिर्वा स्वाभाविकी वृत्तिर्वा
न स्वाभाविकी वृत्तिः, एषा आरोपिता वृत्तिः। शक्तिरारोपितक्रिया इति काव्यप्रकाशकारः। अर्पिता शक्तिः एषः उक्तः। अर्थात् शब्दोपरि वक्ता तां शक्तिं तत्काले अर्पयति, एक्स्ट्रा एकं बलं सः ददाति। इदानीं त्वया सः अर्थः अपि प्रतिपादनीयः। गङ्गायां घोषः इत्यत्र तीररूपार्थः अपि त्वया प्रतिपाद्यते। गङ्गा प्रवाहरूपमर्थं प्रतिपादयतु, किन्तु तमर्थं वयं न स्वीकुर्मः। तव तत् कार्यमस्ति खलु, तत् करोतु। तीररूपार्थोऽपि दर्शनीयः त्वया। तेव लक्ष्यदर्शनाङ्कनयोः धातुः। तर्हि तदा शब्दः उक्तवान्, ओ मया वाच्यार्थः अपि प्रतिपादयितुं शक्यः, अपरार्थः अपि प्रतिपादनीयः, तर्हि एक्स्ट्रा शक्तिं ददातु, बलं ददातु। आरोपः कृतः। मुख्यार्थभङ्गः यथा स्यात् तथैव वाक्यविन्यासः। रूढिप्रयोजनयोर्मध्ये अन्यतमस्य अंशस्य निक्षेपः कृतः। तदा अपराशक्ति अन्यमर्थं प्रतिपादयति। शब्दोपरि आरोपिता शक्तिः। आरोपः केन कृतः? वक्त्रा कृतः तत्काले। अग्निर्माणवकः इत्यादिषु तथैव। अग्निशब्दस्य वह्निरर्थः, माणवकशब्दस्य बालः अर्थः। पृथक् पृथक् अर्थः अस्ति, किन्तु तत्र अग्निशब्दः अग्निसमानः इति अर्थं दर्शयति। वह्निरूपम् अर्थं न दर्शयति, किन्तु सः बाध्यते तात्पर्याभावात्। वक्तुः तत्र तात्पर्यं नास्ति। तर्हि तात्पर्यं विना यः कश्चन शब्दः प्रयोक्तुं शक्यः वा इति चेत् न। यः कश्चन शब्दः यस्मिन् कस्मिंश्चित् अर्थे प्रयुज्यते तदपि न शक्यते। एवं कारणमस्ति चेत् शक्यते। रूढिप्रयोजनयोः अन्यतरं यत्किञ्चित् भवेत्, तथा सति एव मुख्यार्थस्य भङ्गः बाधः यथा स्यात् तथा वाक्यविन्यासः कर्तुं शक्यः। अर्थात् मुख्यार्थभिन्ने अर्थे विवक्षा कर्तुं शक्या। यदा कदापि मुख्यार्थभिन्ने अर्थे विवक्षा न शक्या। वृक्षः गच्छति इति प्रयोगः मया कृतः, यानं गच्छति इत्यर्थः कोऽपि न गृह्णाति तदा। मुख्यभिन्ने अर्थे कथञ्चिदपि विवक्षा कर्तुं न शक्या। एवं कारणं भवेत्। पश्यामः, एषः किमपि विवरणमस्ति। अहं केवलम् इन्ट्रोडक्षन् रूपेण किञ्चित् उक्तवान्। एषः इदानीं वास्तविकं विवरणमस्ति। कलिङ्गसाहसिकः इत्यादौ कलिङ्गादिशब्दः देशविशेषादिरूपे स्वार्थे असम्भवन् यया शब्दशक्त्या स्वसंयुक्तान् पुरुषादीन् प्रत्याययति। कलिङ्गसाहसिकः इति वाक्यं। कलिङ्गः साहसिकः वर्तते। इदानीं शब्दानाम् अर्थप्रतिपादनरीतिः कीदृशी अस्ति? सङ्केतानुसारेण अर्थं प्रतिपादयति। तर्हि कलिङ्गशब्दः अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति नयेन कलिङ्गदेशं प्रतिपादयति। कलिङ्गः देशवाचकः। साहसिकः यः बुद्ध्या यत्किञ्चित् चिन्तनं विना एव कार्ये प्रवृत्तो भवति, कार्यं करोति, सः साहसिकः। सहसा करोति साहसिकः। विचारं न करोति, सः साहसिकः। एतत् साहसिकत्वं यदि उचिते प्रसंगे अस्माभिः प्रदर्श्यते तर्हि समीचीनपरिणामः अस्ति। तादृशाः केचन भवन्ति, ते साहसिकाः इति उच्यते। यथा सीतां स्वीकृत्य रावणः गच्छन् आसीत्, तत्र मध्ये मार्गं जटायुः पक्षी किं कृतवान्? गृध्रः
गत्वा हे त्यजतु पत्नीं रामस्य पत्नीं चोरयन्नस्ति किं त्यजतु इति फैटिङ्ग् कृतः। विचारं न कृतवान् सः रावणः शूरः मां कदाचित् मारयति पातयति पुनः अस्य सविधे शस्त्रं नास्ति खड्गः नास्ति किमपि नास्ति पक्षी वनपक्षी मया शक्यते वा इत्यादिकं न चिन्तितं साक्षात् फैटिङ्ग् एव कृतं तत्र साहसिकत्वं युज्यते। कदाचित् मूर्खाः साहसिकत्वं प्रदर्शयन्ति तदा तत् दुष्परिणामं जनयति। कलिङ्गाः साहसिकाः कलिङ्गदेशीयाः सैनिकाः ये सन्ति साहसिकाः कलिङ्गाः केपि अत्र सन्ति वा कलिङ्गा ओडिशा प्रदेशीयाः न सन्ति कलिङ्गाः साहसिकाः सैनिकाः शत्रुसेना आगच्छति चेत् भोजनं कुर्वन् सः तिष्ठतु सैनिकः अथवा जपं कुर्वन् तिष्ठति यत्किमपि सर्वं त्यक्त्वा झटिति गच्छति पूर्वापरं न चिन्तयति देशरक्षणं तत् कलिङ्गः साहसिकः बहुशूरः इति प्रसिद्धः। अत एव रात्रिकाले वञ्चनमार्गेण आगत्य अशोकचक्रवर्ती नाशितः। कलिङ्गदेशे युद्धं कृतवान् खलु रात्रिकाले आगतः वञ्चनमार्गेणैव गतवान्। अशोकचक्रवर्ती समीचीनः नास्ति। स पितरं कारागृहे स्थापितवान् त्रीन् भ्रातॄन् हत्वा सिंहासनम् आरूढवान्। अयं महाजनः इति पूज्यते। परं वैदिकधर्मे किमपि स्वारस्यं नास्ति इति बौद्धधर्मं स्वीकृतवान् मूर्खः। अशोकचक्रवर्ती सम्यक् अस्ति इति मा भावयतु। वैदिकधर्मे का क्षतिः त्वया दृष्टा दर्शयतु। पुनः बौद्धाः अशोकस्तम्भः अशोकलाञ्छनं चक्रम् इत्यादिकं ध्वजेऽपि अस्ति भारतस्य ध्वजे किं कृतं त्वया महत् कार्यं किमपि न कृतं। कलिङ्गदेशीयाः वञ्चनया मारिता अन्यथा न। कलिङ्गः साहसिकः तत् प्रसिद्धं वाक्यम्। कलिङ्गः इति शब्दस्य संकेतानुसारेण अर्थः कलिङ्गदेशः। कलिङ्गदेशं प्रविशति चेत् भवान् प्रविष्टवान् वा कलिङ्गदेशं भवान् प्रविष्टवान् वा बोधायन धर्मसूत्रे उक्तमस्ति कलिङ्गदेशं प्रविशति चेत् चान्द्रायणव्रतं कर्तव्यं प्रायश्चित्तं धर्मसूत्रे उक्तम्। किमर्थम् इत्यादिकम् अहं न जानामि। सः तत्र गच्छति चेत् मलिनो भवति तस्मात् प्रायश्चित्तम् उक्तम्। बोधायन धर्मसूत्रग्रन्थं पठन्तु अस्ति प्रायश्चित्तप्रकरणं। कलिङ्गदेशम् आगच्छति चान्द्रायणं कर्तव्यम्। चान्द्रायणव्रतं भवद्भिः ज्ञायते वा? चान्द्रायणव्रतं क्लिष्टमस्ति। कलिङ्गदेश भवान् गतवान् वा? कलिङ्गदेशं गतवान् प्रायश्चित्तं न क्रियते तर्हि पापम् अनुभवति अग्रिमजन्मनि अस्मिन् जन्मनि न एतज्जन्म पूर्वजन्मनि कृतानां कर्मणाम् अनुभवार्थं सिद्धमस्ति। इदानीं प्रायः कृषिकार्यं चलति खलु कृषिकर्म इदानीम् अस्माभिः यद् अन्नं भुज्यते इदानीमेव कृषिकर्मणा निष्पादितं धान्यं तन्न भवति।
पूर्वस्मिन् वर्षे निष्पादितं धान्यं तथैव अग्रिमजन्मनि तु भवति प्रायश्चित्तं कर्तव्यं। प्रायो नाम तपः प्रोक्तं चित्तं निश्चय उच्यते। तपो निश्चय संयुक्तं प्रायश्चित्तमिति स्मृतम् इति प्रायश्चित्तशब्दस्य अर्थः। तपो निश्चय संयुक्तं प्रायश्चित्तमिति स्मृतम्। भवतु कलिङ्गः साहसिकः अदृष्ट्वा एव कार्यं करोति। रजनीकान्त फिल्म मध्ये रजनीकान्त न पश्यति, सौधतः तत्र जम्प् करोति रक्षणार्थं वा, मया शक्यते वा अथवा मम मृत्युः स्याद्वा एवं क्रियते चेत् एवं न पश्यति। रजनीकान्त चलच्चित्रं न दृष्टं वा भवद्भिः? रजनीकान्तस्य सामान्यमानवः तथा न करोति। रजनीकान्त फिल्म मध्ये यादृश हीरो भवति, सामान्यमनुष्यः तथा न भवति। साहसिक अविचार्य एव कार्यं करोति। अविचार्य एव यः कार्यं करोति सः साहसिकः इति साहसिकशब्दस्य अर्थः। इदानीं कलिङ्गदेशः साहसिको भवति वा? न भवति। अभिधा यान् अर्थान् उपस्थापितवती तेषाम् अर्थानां मध्ये सम्बन्धः न शक्यः योग्यतायाः अभावात्। योग्यता नास्ति इति कथमुच्यते? कलिङ्गदेशः अयं कश्चन भूप्रदेशः भवति। भूप्रदेशे साहसिकत्वधर्मः अयं चेतनधर्मः प्राणिधर्मः स्थातुं नार्हति। तथा नास्ति। उत्पीठिका अत्यन्तं बुद्धिमती अस्ति एवमुच्यते। एवं ग्रन्थः बहु बुद्धिमान् एवं तु न उच्यते। तथैव कलिङ्गदेशे साहसिकत्वं न भवति, साहसिकत्वस्य प्राणिधर्मत्वात्। तर्हि मुख्यार्थबाधः जातः। मुख्यार्थबाधः इत्यस्य तात्पर्यम् अभिधया उपस्थापितानाम् अर्थानां सम्बन्धं कल्पयितुं न पारयति तात्पर्यभूतः। तदा मुख्यार्थः तिरस्क्रियते। तदा अपराशक्तिः लक्षणाशक्तिः अभिधा तु स्वकार्यं कृतवती, विरता जाता, अपरमर्थं प्रदातुं न पारयति स्मात् शब्दस्थिता अपराशक्तिः सा किं करोति? पश्यति किं किम् अस्ति, वक्तुः तात्पर्यं किम्। रूढिप्रयोजनयोर्मध्ये अन्यतरं किञ्चिदस्ति वा? त्वं सर्वं पश्यतु। एवमस्तीति कारणादेशः मुख्यार्थबाधः यथा स्यात् तथा एव वाक्यविन्यासं कृतवान् इति मत्वा अपरम् अर्थं ददाति। तदा किं भवति? कलिङ्गदेशः इति अर्थः दूरीक्रियते। कलिङ्गदेशवासी, देशवासी जनः इति स्वीक्रियते। तदा देशवासी जनः साहसिकः अन्वयः भवति। प्रयोजनं तत्र किं प्रयोजनम् इति प्रश्ने सति प्रयोजनं नास्ति, रूढिः। रूढिर्नाम बहोः कालात् प्रयोगाभ्यासः, प्रयोगप्राचुर्यं रूढिः इत्युच्यते। तथा प्रयोगः दृष्टः। तत् व्याकरणादिदृष्ट्या साधु भवति वा असाधु भवति वा इति न ज्ञायते। बहोः कालात् ईदृशः प्रयोगः रूढिः। भारतदेशः क्रीडायां जयं प्राप्तवान् इति उच्यते। भारतदेशः न प्राप्नोति, देशः न प्राप्नोति। महात्मा गान्धी मरणात् समग्रो देशः शोकसागरे मग्नः इति उच्यते।
शोकसागरे मग्नः। नेहरूमरणानन्तरं किं जातम् अहं चिन्तयामि, प्रायः हर्षसागरे मग्नः। एवं स्यात्। देशः सागरे मग्नो भवति। समग्र देश एव सन्तुष्टो जातः। एवमुच्यते। रूढिः। किन्तु अस्माभिः यानं दृष्ट्वा वृक्षो गच्छति इत्यादि प्रयोगः न क्रियते। यानं गच्छत् भवति, ओ वृक्षः गच्छति इति न भवति। कश्चन जलं पाति, यथा शिलां पाति, एवं प्रयोगः। मुख्यार्थभिन्ने विवक्षा नाम येन केनचित् मार्गेण विवक्षा इति न। रूढिमाश्रित्य अथवा प्रयोजनमाश्रित्य। अत्र रूढिः अस्ति। रूढिः कथं ज्ञायते? भाषाभ्यासेन ज्ञायते। उत्तमवृद्धव्यवहारः कर्तव्यः अस्माभिः। उत्तमवृद्धैः साकं व्यवहारः कर्तव्यः, तेन एवम् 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 इति ज्ञानं भवति। सः कथयति, कलिङ्गः साहसिकः इत्यादौ कलिङ्गादिशब्दः देशविशेषादिरूपे स्वार्थे असम्भवन्। कलिङ्गशब्दः यत्किञ्चित् देशं प्रतिपादयति खलु, तस्मिन् अर्थे असम्भवन्। अयुक्तः सन् असाधुः भूत्वा यया शब्दशक्त्या स्वसंयुक्तान् पुरुषादीन् प्रत्याययति। स्वसंयुक्तान् नाम स्वेन साकं संयोगसम्बन्धेन स्थितान् पुरुषादीन्। पुरुषाः कलिङ्गदेशीयपुरुषाः संयोगसम्बन्धेन सन्ति तस्मिन् देशे। संयुक्तान् संयोगसम्बन्धेन स्थितान् पुरुषादीन् प्रत्याययति। प्रत्याययति नाम ज्ञापयति, प्रतिपादयति। प्रत्येति नाम जानाति। प्रत्येति तस्य निच् प्रत्ययः क्रियते चेत् प्रत्याययति। जानाति प्रत्येति, ज्ञापयति प्रत्याययति। यया च गंगायां घोषः इत्यादो गंगादिशब्दः जलमयादिरूपार्थवाचकत्वात् प्रकृते असम्भवन् स्वस्य सामीप्यसम्बन्धसम्बन्धिनं तटादिं बोधयति। सा शब्दस्य अर्पिता स्वाभाविकेतरा ईश्वरानुद्भाविता वा शक्तिः लक्षणा नाम। सम्यक् उक्ता। समासेन सर्वं विवृतः। यया च शक्त्या गंगायां घोषः इत्यादि वाक्ये गंगादिशब्दः जलमयादिरूपार्थवाचकत्वात् प्रकृतेन सम्भवति। गंगाशब्दः यः अस्ति सः जलमयरूपमर्थं प्रतिपादयति। जलमयं जलप्रवाहः, जलप्रवाहः अपि जलमयः। जलप्रवाहार्थे सम्भवति, तद्भिन्ने तु न सम्भवति। किन्तु वक्तुः विवक्षा तथा नास्ति। तस्मात् प्रकृते असम्भवन्, प्रकृते अयुक्तः भूत्वा स्वस्य सामीप्यसम्बन्धसम्बन्धिनं, सामीप्यसम्बन्धयुक्तम् इत्यर्थः। सामीप्यसम्बन्धेन सम्बद्धं, सामीप्यसम्बन्धसम्बन्धिनं तटादिं बोधयति। तटादिरूपमर्थं बोधयति, प्रतिपादयति। यया शक्ति, सा शक्तिः लक्षणं। सत्यं गंगाशब्दः प्रथमं गंगाप्रवाहे घोष इत्याकारकमर्थम् अभिधया प्रतिपादयति। स च अर्थः प्रकृते न सम्भवति, असम्भव। सः शब्दः किं करोति तदा? अपरया शक्त्या प्रयोजननिमित्तेन
सामीप्यसम्बन्धसम्बद्धं तटादिं प्रतिपादयति येन वाक्यार्थ सम्यक् संगच्छते वक्तुः तात्पर्यमपि सिद्ध्यति सा शब्दस्य अर्पिता शक्तिः अर्पिता स्वाभाविकेतर इत्यनेन प्रतिदर्शितवान् एषा स्वाभाविकी शक्तिः न भवति शब्दस्य स्वाभाविकी शक्तिः का अभिधा स्वाभाविकी शक्तिः सहजतया ईश्वर अनुद्भाविता वा एषा सहजा शक्तिर्नास्ति इत्यस्य पर्यायं प्रदर्शयति ईश्वर अनुद्भाविता वा अभिधा तु ईश्वरेण उद्भाविता भवति ईश्वरेणैव परिकल्पिता शक्तिः खलु अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति सृष्टिकाले ईश्वरः कृतवान् एषा शक्ति ईश्वरेण अनुद्भाविता असृष्टा अर्थात् तत्काले वक्त्रा एव समारोपिता वा शक्तिः लक्षणा नाम पूर्वत्र लक्षणायाः स्वीकारे हेतुः रूढिः पूर्वत्र नाम कलिङ्गस्साहसिका इति वाक्ये हेतुः रूढिः रूढिः इति शब्दस्य अर्थं दर्शयति प्रसिद्धिरेव प्रसिद्धिः बहोः कालात् तथैव प्रयोगप्राचुर्यं प्रसिद्धिः इत्युच्यते उत्तरत्र गङ्गातटे घोषः किञ्चित् विवरणीयमस्ति